ஸ்ரீஹரையே நமஹரையே நமஹரையே நம சர்க்கம் முப்பத்தி ஐந்து ஸ்லோகங்கள் அறுபத்தி ஒன்று முதல் எண்பத்தி ஒன்பது வரை மரிய தவ நாசம் வைதே வாழின अस्माकं मरणं च जटायुषः तेषां न स्वामि सन्देशान् निराशानामुमूर्षतां कार्यहेतोरिवायातः महान् गृद्रराजस्य सोदर्यः सम्पातिर्नाम गृद्रराट् श्रुत्वा भ्रातृवदं कोपाद् इदं वचनमब्रवीत् यवीयान् केन मे भ्राता हतः क्वचनिपातितः एतदाख्यातुमिच्छामि भवद्भिर्वाणरोतमाः अङ्गतोऽकथयत्तस्य जनस्थाने महद्वदं रक्षसा भीमरूपेण त्वामुद्दिश्य जटायुषो जटायुषोपदं श्रुत्वा दुःखितः सो ऋणात्मजः त्वामाहसवरारोहे वसन्तीं रावणालये तस्य तद्वचनं श्रुत्वा सम्पातेर् प्रीतिवर्धनम् अङ्गदः प्रमुखाः सर्वे ततः सम्प्रस्थिता वयं विन्ध्यादुत्ताय सम्प्राप्ताः सागरस्यान्तमुत्तरं त्वद्दर्शनकृतोत्साह हृष्टास्तुष्टाः पवङ्गमाः अङ्गदप्रमुखाः सर्वे वेलोपान्तमुपस्थिताः चिन्तां जग्मः पुनर्भीताः त्वद्दर्शनसमुत्सुकाः अताहं हरिसैन्यस्य सागरं प्रेक्ष्य सीदतः व्यवदूय भयं तीव्रं योजनानां शतं प्लुतः लङ्का चापि मया रात्रौ प्रविष्टा राक्षसाकुला। रावणश्च मया दृष्टः त्वं च शोक परिप्लुता ये तत्ते सर्वमाख्यातं यथा वृत्तमनिन्दिते अभिभाषस्व मां देवि दूतो दाशरतेरहं। तं मां रामकृतोद्योगं त्वन्निमित्तं मिहागतम् सुग्रीवसचिवं देवि देवी पवनात्मजं कुशली तव काकुत्स्थः सर्वशस्त्रभृतां वरः गुरोराराधने युक्तो लक्ष्मणश्च सुलक्षणः तस्य वीर्यवतो देवि भर्तुस्तव हिते रतः अहं ह्येकस्तु सम्प्राप्तः सुग्रीववचनादिह मये यमसहायेन चरता कामरूपिणा दक्षिणादिघनुक्रान्ता त्वन्मार्गविचयिषिणा दिष्ट्याघं हरिसैन्यानां त्वन्नाशमनुशोचताम् अपनेष्यामि सन्तापं तवादिगमशंसनात् दिष्ट्या हि मम न व्यर्थं देवी सागर लणं प्राप्स्यं यघमिदं दिष्ट्या त्वद्दर्शनकृतं यशक राघवश्च मगावीर्यग क्षिप्रं त्वामभिपत्स्यते समित्रबान्धवं हत्वा रावणं राक्षसादिपं माल्यवान्नाम वैदेही गिरीनामुत्तमो गिरिः ततो गच्छति गोकर्णं पर्वतं केसरी हरिः स च देवर्षिभिर्दिष्टः पिता मम मघाकपिः दीपते दीपतेः पुण्ये शम्बसादनमुद्धरत् तस्याहं हरिनक्षेत्रे जातो वातेन मैथिली हनुमानिति विख्यातो लोके स्वेनैव कर्मणा विश्वासार्तं तु वैदेही भर्तुरुक्तामया गुणागा अचिरात्रागवो देवी त्वामितो नैतानगे। एवं विश्वासिता सीता हे दुभिश्शोकर्षिता उपपन्नैरभिज्ञानैः दूतं तमवगच्छति अतुलं च गता हर्षं प्रहर्षेण च जानकी नेत्राभ्यां वक्रपक्ष्मभ्यां मुमोचानन्दजं जलौ चारुतद्वदनं तस्याः ताम्रशुक्लाय क्षणौ अशोभदविशालाक्ष्या राघुमुक्तयुवोडुराट् हनुमन्तं कपिं व्यक्तं मन्यते नन्यतेति सा अतो वाचा हनुमांस्ताम् उत्तरं प्रियदर्शना, ये तत्ते सर्वमाख्यातं समाश्वसि मयिली किं करोमि कथं वाते रोचते प्रतियां यहो हते सुरे संयतिशम्भसाधने कपिप्रवीरेण महर्षिचोदनात् ततोऽस्मि वायुप्रभवो हि मैथिली प्रभावतस्तत्प्रतिमश्च वानरः इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे विश्वासोत्पादनं नाम पञ्चत्रिंशत्